आपदुद्धारणस्तोत्रम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। आर्तानामार्तिहन्तारं भीतानां भीतिनाशनं द्विषतां कालदण्डं तं रामचन्द्रं नमाम्यहम्। अग्रतः पृष्ठतश्चैव पार्श्वतश्च महाबलौ आकर्णपूर्णधन्वानौ रक्षेतां रामलक्ष्मणौ। सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन्ममाग्रतो नित्यं रामः पातु स लक्ष्मणः। नमः कोदण्डहस्ताय सन्धीकृतशराय च खण्डिताखिलदैत्याय रामायापन्निवारणे। रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतायाः पतये नमः। अच्युतानन्दगोविन्दनामोच्चारणभेषजात् नश्यन्ति सकलारोगाः सत्यं सत्यं वदाम्यहम्। अच्युतानन्दगोविन्दविष्णो नारायणामृता रोगान्मे नाशयाशेषानाशु धन्वन्तरे हरे। अच्युतानन्दगोविन्दविष्णो धन्वन्तरे हरे वासुदेवाखिलानस्य रोगान्नाशय नाशय। अच्युतानन्दगोविन्द सच्चिदानन्द शाश्वता मच्चेतो रमतां नित्यं त्वच्चारुचरणाम्बुजे। यज्ञेशाच्युतगोविन्द माधवानन्तकेशव कृष्णविष्णो हृषीकेश वासुदेव नमोऽस्तु ते। श्रीकृष्णविष्णो नृहरे मुरारे प्रद्युम्न सङ्कर्षण वासुदेव अजानिरुद्धामलविश्वरूपा त्वं पाहि नः सर्वभयादजस्रम्। हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे। जले विष्णुस्थले विष्णुः विष्णुराकाशमुच्यते। स्थावरं जङ्गमं विष्णुः सर्वं विष्णुमयं जगत्। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज। अहं त्वां सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। सत्यं सत्यं पुनः सत्यमुद्धृत्य भुजमुच्यते। वेदाच्छास्त्रं परं नास्ति न दैवं केशवात् परम्। शरीरे जर्जरीभूते व्याधिग्रस्ते कलेबरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः। आलोड्य सर्वशास्त्राणि विचार्य च पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायणो हरिः। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतेः स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष जनार्दन। आपदुद्धारणस्तोत्रं सम्पूर्णम्।